सुरससुबोधा विश्वमनोज्ञा ललिता हृद्या रमणीया अमृतवाणी संस्कृतभाषा नैव क्लिष्टा न च कठिना। अयि सुरभारती समुपासकाः संस्कृतानुरागिणः प्रियाः श्रोतारः नमस्कारः। संस्कृतसाप्ताहिकी इत्येतस्मिन् कार्यक्रमे भवतां सर्वेषां हार्दिकं स्वागतम् अभिनन्दनं च। अहं ऋचा झा कार्यक्रमस्य उद्घोषिका उपस्थितास्मि नूतनमङ्कम् आदाय। आगच्छन्तु सर्वप्रथमं शृण्मः पुरुषोत्तमशर्मणा प्रस्तुतम् अद्यतनं सुभाषितम्। धनधान्यप्रयोगेषु विद्याया सङ्ग्रहेषु च आहारे व्यवहारे च त्यक्तलज्जः सुखी भवेत्। अर्थात धन धान्य के प्रयोग में, विद्या के संग्रह में, आहार में और व्यवहार में जो व्यक्ति संकोच नहीं करता वह सुखी रहता है। धन्यवाद। अहो सुन्दरम्। प्रियमित्राणि, अग्रे सरामः सम्प्रति प्रसङ्गप्रभागं प्रति, यत्र सुमधुरस्वरेण गायति अस्मदीया सहयोगिनी रिङ्कू जोशी। ॐ श्री परमात्मने नमः। अथ पञ्चदशोऽध्यायः। पुरुषोत्तमयोगः। श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। अधश्चोर्ध्वं प्रसृतास्तस्य शाखाः गुणप्रवृद्धा विषयप्रवालाः। अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके। न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा। अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात्। वायुर्गन्धानि वाशयात्। वायुर्गन्धानि वाशयात्। कर्णप्रिया सुमधुरा वाणी। अयि सम्मान्याः श्रोतारः, सम्प्रति साप्ताहिकी वार्ता प्रभागे प्रस्तूयते साप्ताहिकः वैश्विकवृत्तान्तः। साम्प्रतं साप्ताहिकी वार्ताः आदाय उपस्थिता अस्ति अस्मदीया सहयोगिनी निधिः झा। प्रधानमन्त्रिणा श्रीनरेन्द्रमोदिना निगदितं यत् विश्वस्य न केनापि राष्ट्रनेत्रा भारताय सिन्दूराभियानस्य पर्यवसानं परामृष्टम्। लोकसभायां विशेषचर्चावधौ श्रीमोदी स्वकीय प्रत्युत्तरे प्रोक्तवान् यत् अमेरिकायाः बाध्यतायां पाकिस्तानेन सह युद्धविरामसन्धिः नैव अवर्तत। अनेनैव सह तेन विपक्षस्य आरोपाः अपाकृताः। प्रधानमन्त्रिणा घोषितं यत् सिन्दूराभियानम् अधुनापि जायमानं वर्तते। निर्वाचनायोगेन विशेष पुनरीक्षण प्रयोजनस्य अन्तर्गतं बिहारराज्ये निर्वाचननामावली प्रारूपस्य प्रकाशनं क्रियते। निर्वाचननामावली प्रकाशनात् पूर्वं मुख्यनिर्वाचनायुक्तेन ज्ञानेश कुमारेण प्रदत्ते सन्देशे उक्तं यत् बिहारस्य 43,200 निर्वाचनाधिकारिणः मतदातॄन् राजनीतिकपक्षान् च आमन्त्रणं कुर्वन्ति, ये नामावल्यां दृश्यमानानां दोषाणां विषये आक्षेपं दातुं शक्नुवन्ति। एवमेव एते आक्षेपाः अगस्त मासस्य प्रथमदिनाङ्कात् सितम्बर मासस्य प्रथमदिनाङ्कं यावत् दातुं शक्यन्ते। अयि संस्कृतसेवारताः प्रियाः श्रोतारः, साप्ताहिकी वार्तानन्तरं पुनः उपस्थिताहं ज्ञानविज्ञानप्रभागान्तर्गतम् एकं साक्षात्कारम् आदाय। अस्माभिः साकं संवादाय उपस्थिता अस्ति अस्माकं सहयोगिना
सुरेश चंद्र शर्मणा सह दिल्ली विश्वविद्यालयस्य कमला नेहरू महाविद्यालयस्य संस्कृत विभागस्य प्रोफेसर सुषमा चौधरी वर्या। ब्रह्म जीव जगत इत्येतेषां व्याख्या अथ परमज्ञान पराविद्या सर्वोच्च ज्ञानस्य दर्शनं यत्र समुपलभ्यते तन्नाम उपनिषद इति। एतस्मिन् विषये एव संवादाय आकाशवाण्याम् अद्य अस्माभिः सह समुपस्थिता आचार्या डॉक्टर सुषमा चौधरी वर्या। महोदये, आकाशवाण्यां भवतीनां वाग्वचोभिः हार्दिकम् अभिनन्दनं स्वागतम्। नमस्कारः, धन्यवादाः। अहमपि धन्योऽस्मि। महोदये, उपनिषद इत्यस्य को अभिप्रायः अथ उपनिषद शब्दस्य व्युत्पत्ति विषये च अस्माकं श्रोतारः ज्ञातुमिच्छामः। ॐ असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मामृतं गमय। ॐ उपनिषद वाङ्मयः भारतीयमनीषायाः अलौकिकाः प्रकाशस्तम्भः अस्ति। उपनिषदः अनादिकालतः मानवपन्थाः नित्यम् आलोकिताः भारतीयमनीषिणां जीवनेन जगता पारमार्थिकतत्त्वेन च सम्बन्धितविचारधारायाः विशदवर्णनम् एतेषु ग्रन्थेषु प्राप्यते। उप एवं नि उपसर्गपूर्वकं सद्धातोः क्विप प्रत्यये कृते उपनिषत् शब्दः निष्पद्यते। सद्धातोः त्रयः अर्थाः सन्ति। विशरणम् अर्थात् नाशः, गतिः अर्थात् प्राप्तिः तथा च अवसादनम् अर्थात् शिथिलीकरणम्। अतः येन ज्ञानेन यया विद्या वा परमात्मनः साक्षात्कारं स्यात् सा विद्या अथवा ज्ञानमेव उपनिषद् अस्ति। अस्माकं तत्त्वज्ञाः तपोनिष्ठाश्च ऋषयः मनुष्यान् जीवनस्य तां कलां ख्यापितवन्तः यया अस्माकं जीवनं सार्थकं भवितुं पारयति। भवत्या सम्यक्तया प्रख्यापिता व्युत्पत्तिपरका व्याख्या। महोदये, सम्प्रति प्रश्नः यत् उपनिषदः कियत् रूपेण विभक्ताः, उपनिषदः कति सन्ति इति विषये ज्ञानप्रकाशः। अद्य प्रायः 12,100 उपनिषदः प्राप्यन्ते। मुक्तिकोपनिषदे उपनिषत् संख्या 8,100 इति उक्तम्। सम्भवतः तदनन्तरम् अपि अन्योपनिषदां रचना सञ्जाता। 11 उपनिषदः प्रमुखरूपेण स्वीक्रियन्ते, यासु शङ्कराचार्येण भाष्याणि कृतानि। ताः सन्ति ईश, केन, कठ, प्रश्न, मुण्डक, माण्डूक्य, तैत्तिरीय, ऐतरेय, छान्दोग्य, बृहदारण्यक, श्वेताशतर उपनिषद च। महोदये, जीवन दर्शनम् उपनिषत्सु मूलभावत्वेन स्थानं भजते। ज्ञातुमिच्छामः यत् दार्शनिकं चिन्तनम् उपनिषत्सु कथं प्राप्यते। वस्तुतः मनुष्यः विवेकशीलः मननशीलश्च प्राणी। भौतिक समृद्ध्या सहैव आत्मिकोन्नति प्राप्तिः मानवाय संभवा अस्ति। उपनिषत्सु इन्द्रियनिग्रहः, आहारगतशुद्धता, मनोनिग्रहः, त्यागपूर्वकं कर्म, सत्यनिष्ठा च इत्यादयः अनेके उपायाः प्रदर्शिताः, यान् अनुसृत्य मनुष्यः स्वजीवनं श्रेष्ठतमम् उदात्तं च कर्तुं शक्नोति। साम्प्रतिके भौतिकवादस्य युगे मनुष्यः भौतिकसुखानि सर्वस्वरूपेण स्वीकृत्य तत्रैव निमग्नः भवति, यत् समीचीनं नास्ति। अतः उक्तं कठोपनिषदि तस्य निराकरणाय आत्मानं रथिनं विद्धि, शरीररथमेव तु, बुद्धिं तु सारथिं विद्धि, मनः प्रग्रहमेव च। अतः बुद्धिरूपिण्या सारथिना मनरूपी प्रग्रहम् आकृष्य इन्द्रियरूपिणः अश्वाः नियन्त्रणीयाः। एवम् इदं मानवशरीरम् अन्नमूलकं वर्तते। अस्य निर्मितिः अन्नाद् भवति। भुक्तस्य अन्नस्य स्थूलात् अंशात् मलं, मध्यम अंशात् धातुः, सूक्ष्मतम अंशात् च मननिर्माणं भवति। अतः स्वस्थाय निरोगाय च शरीराय
सात्विक मनसे च आहारगत शुद्धता अनिवार्या अस्ति। जीवनस्य उत्कृष्टतायै मनसः एकाग्रता आवश्यकी वर्तते। मनोनिग्रहस्य सरलतमः उपायः ओङ्कारस्य जपं विद्यते। मुण्डकोपनिषदि प्रणव उपासनायाः निर्देशः प्राप्यते। यथा प्रणवो धनुः शरो ह्यात्मा ब्रह्म तल्लक्ष्यं मुच्यते, अप्रमत्तेन वेदव्यं शरवत्तन्मयो भवेत्। एवं यथा शरः तल्लक्ष्यमयः भवति तथैव जीवात्मापि ब्रह्ममयो भवति। भारतीय जीवन दर्शने कर्मणः विशेषमहत्त्वं विद्यते। मनुष्यै कर्म सम्पादयन् शतवर्षपर्यन्तं जिजीविषा कार्या। लोभः न कर्तव्यः। यथा उक्तम्, ईशावास्यमिदं सर्वं यत्किञ्च जगत्यां जगत् तेन त्यक्तेन भुञ्जीथा मा वृथः कस्यचित् धनम्। अतः त्यागपूर्वकं जीवनयापनं च करणीयम् इति। एवमेव वयं जानीमः, सत्येनैव धर्मप्रतिष्ठा भवति। अतः सत्यभाषणात् मा प्रमदितव्यम्, अर्थात् सर्वदा सत्यभाषणं च करणीयम्। मुण्डकोपनिषदि उक्तं सत्यमेव जयति नानृतम् इति, यत् च भारतसर्वकारस्य ध्येयवाक्यम् अपि अस्ति। महोदये, उपनिषद जीवन दर्शनमाधृत्य समाचरितस्य संवाद प्रभागस्य अन्तिमे अंशे भवत् सन्देशः कः, येन जनाः सम्यक् जीवन दर्शनं ज्ञातुं समाचरितुं वा समर्थाः भवेयुः। साम्प्रतिके काले मनुष्यान् हिरण्यमयी वस्तूनि प्रतिक्षणं प्रभावयन्ति। प्रायः इदं सर्वैः विस्मृतं यत् भोगा न भुक्ता वयमेव भुक्ता, तृष्णा न जीर्णा वयमेव जीर्णा। यतो हि अद्य पश्चिमी सभ्यतायाः प्रभावात् जीवनमूल्यानि उपेक्षितानि। येषां रक्षणाय वृद्धये च उपनिषद् ज्ञानं प्रभावयुक्तं विद्यते। एवं निश्चितरूपेण वक्तुं शक्यते यत् पश्चिमी सभ्यतायाः भोगवादिदृष्टेः अपाकरणाय असतो मा सद्गमय, तमसो मा ज्योतिर्गमय, मृत्योर्मामृतं गमय इति उपनिषद् आलोकः आवश्यकः। ऋषिभिः मनुष्याणाम् ऐहिक पारलौकिकयोः भौतिक आध्यात्मिकयोः च उभयोः पक्षयोः सन्तुलनार्थं सा दृष्टिः प्रदत्ता, यया प्रेयसमार्गस्य अनुसरणं कृत्वा श्रेयसमार्गस्य पथिगम्यमानः सः निःश्रेयससिद्धिः कर्तुं शक्नोति इति। महोदये, उपनिषद जीवन दर्शन विषये भवत्या प्रतिपादितैः आशिः वचोभिः वयम् अनुगृहीताः। आकाशवाण्याम् अस्माभिः सह संवादाचरणाय पौनः पुण्येन हार्दाः धन्यवादाः। धन्यवादाः। जयतु भारतं, जयतु संस्कृतम्। मन्येऽहं यत् अनेन संवादेन भवन्तः सर्वे निश्चयमेव लाभान्वितं भविष्यन्ति। अयि रसिकाः श्रोतारः, आगच्छन्तु संस्कृत दिग्दर्शन प्रभागे, यत्र विश्वे संस्कृत संवर्धनाय अनुष्ठितानां कार्यक्रमाणां विषये सविस्तरं संसूचयति अस्मदीया सहयोगिनी सुषमा कुमारी। राजकीय संस्कृत महाविद्यालये काजीपुर पटनायां नेक् ग्रेड बी इत्यस्य कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयस्य अंगीभूत स्नातकोत्तर एकांशेन ऑफलाइन ऑनलाइन माध्यमयोः एकदिवसीया विशिष्टा व्याख्यानमाला समायोजिता। विषयः मानव जीवन में योग की आवश्यकता इति। मासेऽस्मिन् राजस्थाने जयपुरे ज्योतिष वेद वेदांग संस्कृत संस्थान द्वारा ब्रह्म गायत्री रहस्यं विषयम् आधृत्य विशिष्टं व्याख्यानमेकम् आयोजितम्। केओनझार धरणीधर विश्वविद्यालयः आगामि मासे भारतीय ज्ञान परम्परायाः उपजीवत्वेन संस्कृत विषयमालक्ष्य द्विदिवसीयं राष्ट्रिय सम्मेलनम् आयोजयिष्यति। एवमेव सर्वत्र अविरलं प्रवहतु संस्कृतधारा सन्ततम् इति कामयामहे। अयि संस्कृत समाराधकाः, अधुना कार्यक्रमस्य अग्रे बालवल्लरी प्रभागे बालानां सुखबोधाय आत्मानुरञ्जनाय ज्ञानवर्धनाय च ललितमोहन तिवारी प्रस्तौति एकां रुचिकरां कथाम्। पुरा भारतदेशे एकं राज्यम् आसीत्। तत्र
बली नाम राजा आसीत्। सः शक्तिशाली धर्मात्मा च आसीत्। परञ्च एकदा सः राजा अन्यराज्ये आक्रमणं कृत्वा युद्धाय ययौ। तस्मिन्नेव समये कश्चन ऋषिः याज्ञवल्क्यः तं राजानं बलिं दृष्ट्वा उवाच, राजन्, रक्षाबन्धनस्य पर्व समीपं सम्प्राप्तं। भवतः सकाशे रक्षासूत्रं दातुमिच्छामि। राजा अचिन्त्यत्। रक्षासूत्रं? किं तत् युद्धे साहाय्यं करिष्यति? ऋषिः स्मितं कृत्वा अवदत्, रक्षासूत्रं केवलं सूत्रमात्रं नास्ति। एषः स्नेहः, श्रद्धा, आशीर्वादः च अस्ति। भगवतः कृपा तत्र भवति। ततः ऋषिः राज्ञः बलेः हस्ते रक्षासूत्रं बद्धवान्। राजा अपि नम्रतया तं प्रणम्य युद्धाय गतः। युद्धे राजा बली विजयं प्राप्तवान्। सः ऋषेः वचनं स्मृत्वा हृष्टः जातः। तस्मात् दिनात् आरभ्य रक्षाबन्धनं विशेषपर्व जातम्। भगिन्यः स्वभ्रातॄणां हस्तेषु रक्षासूत्रं बध्नन्ति, रक्षणाय प्रार्थनां च कुर्वन्ति। भ्रातरः अपि भगिन्याः रक्षणं कर्तुं प्रतिजानन्ति। एषा कथा अस्मान् दर्शयति यत् रक्षाबन्धनं केवलं सूत्रं न, अपि च प्रेम्णः, विश्वासस्य, रक्षणस्य च प्रतीकभूतमस्ति। अहो समीचीना एषा कथा। प्रियाः श्रोतृवृन्दाः, अग्रिमः प्रभागो अस्ति एकं भारतं श्रेष्ठं भारतमिति। यस्मिन् प्रभागे अस्माकं सहयोगिन्या मुदिता वेताल इत्यनया प्रस्तूयते ऐक्यभावयुतासु भाषासु नानाविधवाक्यानि। प्रथमं वाक्यमस्ति श्रावण मासस्य पूर्णिमायां संस्कृत दिवसः आमान्यते। पहला वाक्य है श्रावण मास की पूर्णिमा को संस्कृत दिवस मनाया जाता है। नेपाली में साउन महीना को पूर्णिमा का दिन संस्कृत दिवस मनाइन्छ। द्वितीयं वाक्यमस्ति अस्मिन् दिने जगति विविधाः सांस्कृतिक कार्यक्रमाः आयोज्यन्ते। दूसरा वाक्य है इस दिन विश्व में अनेक सांस्कृतिक कार्यक्रम आयोजित होते हैं। नेपाली में यस दिन विश्वमा अनेकौं सांस्कृतिक कार्यक्रमहरू आयोजित गरिन्छ। तृतीयं वाक्यमस्ति आकाशवाण्याम् अपि संस्कृत दिवसे कार्यक्रमाः भवन्ति। तीसरा वाक्य है आकाशवाणी में भी संस्कृत दिवस को कार्यक्रम आयोजित होते हैं। नेपाली में आकाशवाणीमा पनि संस्कृत दिवसमा कार्यक्रमहरू आयोजित हुन्छन्। चतुर्थं वाक्यमस्ति श्रावण पूर्णिमायाम् एव रक्षाबंधन पर्व आचर्यते। चौथा वाक्य है श्रावण पूर्णिमा के दिन ही रक्षाबंधन पर्व मनाया जाता है। नेपाली में साउने पूर्णिमा का दिन रक्षाबंधन पर्व मनाइन्छ। पंचमं वाक्यमस्ति सर्वेभ्यः श्रोतृभ्यः आकाशवाण्याः पक्षतः संस्कृत दिनस्य रक्षाबंधनस्य च शुभाशयाः। पांचवा वाक्य है सभी श्रोताओं को आकाशवाणी की ओर से संस्कृत दिवस और रक्षाबंधन की शुभकामनाएं। नेपाली में सबै श्रोतागणहरूलाई आकाशवाणी को पक्षबाट संस्कृत दिवस र रक्षाबंधन पर्व को शुभकामना। धन्यवादाः। अहो सम्यक्, भवत्यै साधुवादाः। प्रियाः श्रोतारः, आगता गमनवेला अधुना, किन्तु यथा जानीमो वयं यत् आगामी सप्ताहे संस्कृत दिवसः रक्षाबंधन पर्व च वर्तेते। अतः भवद्भ्यः सर्वेभ्यः हार्द्यः शुभकामनाः। आशासे यत् भवन्तः सर्वे उत्साहेन उल्लासेन च एते द्वे पर्वणि आचरिष्यन्ति। अस्तु श्रोतारः, आगामि सप्ताहे पुनर्मिलिष्यामः इति अस्ति मे वचनं। तावत्पर्यन्तं भवन्तः सर्वे स्वीय जिज्ञासां प्रतिपुष्टि प्रक्रियाम् अस्मभ्यं प्रेषितुं शक्नुवन्ति। अस्माकं ईमेल सङ्केतो वर्तते nhdssanskrit@gmail.com इति। नमो नमः।